नमः सदसे सदसस्पतये। जयति हरिरचिन्त्य सर्वदेवैकवन्द्यः परमगुरुरभीष्टावाप्तितः सज्जनानां निखिलगुणगणार्णो नित्यनिर्मुक्तदोषः सरसिजनयनोऽसौ श्रीपतिर्मानतो नः। अभ्रमं भङ्गरहितं अजडं विमलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहं। श्रीगुरुभ्यो नमः। मान्याः अस्मिन् सदसि अनेके विद्वांसः ज्ञानिनः वाक्यार्थकुशलाश्च ज्ञानपिपासवः सर्वे सात्विकाः तेषां समागमः अत्र अस्ति। एतादृश ज्ञानप्रवाहे ज्ञानसागरे मग्नोऽहं कथं वा पारं करोमि इति न ज्ञायते। ज्ञानसागरतरणं तावत् दुष्करं, तथापि मग्नोऽहं कथं वा पारं करोमि इति न ज्ञायते। तथापि मम प्रयत्नः अस्ति। कारणम् एकमेव, ज्ञानमोहादेव मम प्रयत्नः। अतएव मादृशानां सकाशे मादृशानां पुरुषाणां मनसि निधाय कालिदासेनापि उक्तमस्ति, तितीर्षुर्दुस्तरं मोहात् उडुपे नास्मि सागरम् इति। तेनापि उक्तमस्ति मोहादेव तितीर्षुः अस्मि इति। अतः ज्ञानमोहादेव अहमपि मग्नोऽहं तितीर्षुः अस्मि। एतादृश प्रयत्नः किमर्थम् इत्यपि वक्तुं शक्यते। ज्ञानजन्यफलं तावत् महत्, मोक्षरूपफलमेव, नान्यत् किमपि अस्ति। सर्वे प्राणिनः मोक्षार्थमेव सकलविध साधन अनुष्ठानं प्रयत्नं सर्वमपि कुर्वन्ति। अतः तादृशं फलं तावत् महत् इति कृत्वा मोहादेव मम प्रयत्नः प्रवृत्तिश्च। ज्ञानलव दुर्विदग्धस्य ममापि प्रयत्नः एवमेव, उद्बाहुरिव वामन इव अहमपि अस्मि। अतः तादृशप्रयत्नः सफलं भवतु इति कृत्वा ज्ञानवरेण्यां सकाशे प्रार्थयित्वा इदानीं दत्तोऽहं विषयः द्वैतमतरीत्या जीवस्वरूपमिति। द्वैतमतरीत्या जीवविषयः तावत् बहु अस्ति, वक्तव्यं बहु अस्ति। अल्पसमये तत् अपूर्णं भवति। तथापि संक्षेपेण किमपि जीवमधिकृत्य जीवः नित्यः अणुः ज्ञानस्वरूपः आनन्दस्वरूपः एतादृशरीत्या जीवविषमति अधिकृत्य यथा आचार्यैरुक्तं तत्त्वसंख्याने तद् उच्यते, मया प्रस्तूयते। तत्र आचार्यैः उच्यते, स्वतन्त्रम् अस्वतन्त्रं च द्विविधं तत्त्वमिष्यते इति। द्विविधं तत्त्वं, स्वतन्त्रम् अस्वतन्त्रं च इति। तत्र स्वतन्त्रः भगवान् विष्णुः, स एव स्वतन्त्रतत्त्वं। तस्य अधिकतया वा न्यूनतया अनेके जीवाः सन्ति, अधिकतया तत्समः अधिको वा यः कोऽपि नास्ति इति कृत्वा स्वतन्त्रः भगवान् विष्णुः इति। अस्वतन्त्रं च द्विविधं, भावाभावो इति। अभावोऽपि प्राग्भावः, प्रध्वंसाभावः, सदाभावः इति त्रिविधः। तत्र भावस्तु द्विविधः, चेतनाचेतनत्वेन भावोऽपि द्विविधो मतः इति। भावपदार्थः चेतनः अचेतनः इति द्विविधः भावपदार्थः।
तत्र भावत्वेन परिगणितः चेतनः जीवः, भावपदार्थत्वेन परिगणितः चेतनः जीवः इति। चेतयति इति चेतन, जानाति इति चेतनः ज्ञानवान् जीवः इति। तत्र चेतनमपि द्विविधम्। आचार्यैरुच्यते दुःखस्पृष्टं तदस्पृष्टं द्वेधैव चेतनम् इति। दुःखसम्बन्धः जीवाः केचन, दुःख असम्बन्धजीवाः केचन इति द्विविधम्। तत्र दुःख असम्बन्धचेतना इत्युक्ते रमा एव भवति, तस्यास्तु दुःखलेशोऽपि नास्ति। तत्र सूत्रकारेण उक्तं समना च असृति उपक्रमात् अमृतत्वञ्च आनुपोष्य इति। समना, समा नारायण समा इति तस्या एव तादृशं नाम समना इति। नारायण समा, सा तावत् तस्याः संसार भ्रमणं नास्ति, नित्यमुक्ता, अतः सा तावत् दुःख असम्बद्धा इति। अतः दुःख असम्बद्धत्वेन परिगणिता चेतना इत्युक्ते रमा एव भवति। अन्ये जीवाः दुःखसम्बद्धाः। दुःखसम्बद्धाः जीवाः अपि द्विविधाः भवन्ति। येषां दुःखमस्ति, ये तावत् दुःखसम्बद्धाः भवन्ति, तादृशजीवाः द्विविधाः। दुःखात् विमुक्ताः मुक्तियोग्याः, मुक्ति अयोग्याः इति। दुःखात् विमुक्ताः, तत्र आचार्यैः उक्तं दुःखात् विमुक्ताः इति। केवलं दुःखात् मुक्ताः इति नोक्तं। केवल दुःखाभावस्तावत् सुषुप्तावपि अस्ति इति कृत्वा, अतः आचार्यैरुक्तं विमुक्ताः इति। आत्यन्तिकदुःखनिवृत्तित्वं तदेव। दिनकर्यामपि पश्यामश्चेत् आत्यन्तिकत्वं नाम स्वसमानादिकारण दुःख असमानकालीनत्वम् आत्यन्तिकत्वम् इति उच्यते। तथैव अत्रापि आत्यन्तिकत्वं नाम दुःखप्रागभाव अनवच्छिन्नत्वं, तथा च दुःखप्रागभाव अनवच्छिन्न दुःखाभावविषयकत्वम् आत्यन्तिकत्वम् इति। अतः सर्वथा येन केनापि रूपेण दुःखात् मुक्ताः एतादृशजीवाः मुक्तियोग्याः। मुक्तियोग्यजीवाः अपि पञ्चधा भवन्ति। तत्र के इत्युक्ते आचार्यैरुक्तं देवर्षि पितृप नराः इति। देवाः, ऋषयः, चक्रवर्तिनः, एवं पितरः, एवं मनुष्योत्तमाः इति। तत्र देवास्तावत् ब्रह्म वायुवादयो देवाः, ब्रह्म वायु गरुड शेष इंद्र इत्यादि देवाः ये केचन सन्ति, ते तावत् मुक्तियोग्याः देवाः। ऋषयस्तावत् नारदाद्याः ऋषयः। पितरस्तावत् चिरपितरः। तत्रापि द्वैविध्यमस्ति, चिरपितृ अचिरपितृ इति। चिरपितरः एव मुक्तियोग्याः भवन्ति। तदनन्तरं चक्रवर्तिनः रघु अम्बरीषादयः, एते चक्रवर्तिनः मुक्तियोग्याः। तदनन्तरं मनुष्योत्तमाः नराः। तत्र मनुष्योत्तमाः इत्यत्रापि द्वैविध्यमस्ति। एकगुणोपासकाः, चतुर्गुणोपासकाः इति द्वैविध्यमस्ति। तत्र उच्यते आब्रह्मस्तम्भपर्यन्तं जीवराशयः, ब्रह्मादारभ्य तृणपर्यन्तं जीवराशयः इति। तृणराशयः, तृणजीवाः, एते तावत् एकगुणोपासकाः। तत्र आचार्यरुच्यते आत्मेत्येव परं देवम् उपास्य हरिमव्ययं केचिदत्रैव मुच्यन्ते नोत्क्रामन्ति कदाचन इति। तेषाम् उपासना योग्य गुणं नाम आत्मा स्वामी इत्येव। आत्मा एकगुणमेव तेषाम् उपासनयोग्यः गुणः। अतः एकगुणोपासकाः तृणादिजीवराशयः। तदनन्तरं तृणव्यतिरिक्तजीवाः
चतुर्गुणोपासकाः तदपि आचार्यरुच्यते सच्चिदानंद आत्मेति मानुषैस्तु सुरेश्वरैः इति। सत् चित् आत्मा आनंद परमात्मा तावत् सत्स्वरूपः चित्स्वरूपः आनन्दस्वरूपः आत्मा इति एतादृश चतुर्गुणोपासकाः तृणव्यतिरिक्तजीवाः इति। तत्रापि गन्धर्वाः सन्ति। गन्धर्वाः इत्युक्ते देवगन्धर्वाः मनुष्यगन्धर्वाः एते। तत्र पूर्वमेव उक्तं देवपदेन देवगन्धर्वाः आयान्ति, मनुष्यपदेन मनुष्यगन्धर्वाः आयान्ति। तत्रापि ऊर्वशी अप्सरा एते तावत् एतेपि देवपदेन गृहीतत्वात् तादृशगणे एव ते प्रविशन्ति, मुक्तियोग्याः भवन्ति। तत्र मुक्तियोग्याः जीव अभिमानी चतुर्मुखः सः तावत् जीवोत्तमः इति उच्यते। चतुर्मुखादारभ्यैव सर्वेषाम् उत्पत्तिः। तत्र प्राकृतिकाः इति वदन्ति किल, प्रकृतिस्सकाशात् महत्तत्त्वं तदनन्तरम् अहङ्कारतत्त्वं। तत्र महत्तत्त्वाभिमानी चतुर्मुखः भवति, तस्य सकाशादेव अन्येषां जीवराशीनाम् उत्पत्तिः भवति इति कृत्वा सकलजीवाभिमानी चतुर्मुखः इति। तदनन्तरं मुक्ति अयोग्याः जीवाः तमोयोग्याः। तमोयोग्याः नित्यसंसारिणः इति द्विविधाः। मुक्ति अयोग्याः तमोयोग्याः नित्यसंसारिणः। एवं संसारी नित्यसंसारिणः इत्येव एवम्। अतएव नास्ति ते तावत् इदम् उच्यते तमोयोग्या जीवाः दैत्याः राक्षसाः पिशाचकाः मर्त्यादमाः इति चतुर्धा भवन्ति तमोयोग्याः जीवाः। तत्र ऐत्रेय उपनिषदि प्रथमतः एव उच्यते किल, त्रिविधाः विमुखाः इति। वयांसि वंगावघाद ईरपादाः त्रयः तमोयोग्याः तत्र उक्तं। वयांसि इत्युक्ते खे संचारिणः पिशाचादयः। प्रारम्भतः आरण्यके एवं वयांसि वंगावघाद ईरपादाः इति। वयांसि इत्युक्ते के संचारिणः पिशाचादयः। वंगावघादाः नरभक्षकाः राक्षसाः। ईरपादाः इत्युक्ते असुराः इत्युक्ते ईर इत्युक्ते वायोः यत् ज्ञानभक्तिवैराग्य ऐश्वर्यमस्ति तत्र पादम् ऐश्वर्यमेव एतेषां सकाशे अस्ति, अन्यत् नास्ति इति कृत्वा ईरपादाः इत्युक्ते असुराः ऐश्वर्यमदशालिनः। धर्म ज्ञानभक्तिवैराग्यं तु तेषां नास्ति इति कृत्वा अतः तत्र पादपदेन ऐश्वर्यमेव स्वीकृत्य ऐश्वर्यशालिनः असुराः इति। तथा च तमोयोग्याः दैत्याः राक्षसाः पिशाचकाः मर्त्यादमाः इति चतुर्विधा भवन्ति। तत्र एतेषां तमोयोग्यजीवाभिमानी कः इत्युक्ते कलि। यथा वा जीवाभिमानी चतुर्मुखः भवति तथैव तमोभिमानी सः कः इत्युक्ते कलिः, स एव तमोयोग्यानां जीवानाम् अभिमानी भवति। तदनन्तरं नित्यसंसारिणस्तु मध्यममनुष्याः। आचार्यरुच्यते मध्यमा मानुषा ये तु श्रुतियोग्याः सदैव हि। श्रुतियोग्याः एते तावत् कथम् उपासनं कुर्वन्ति इत्युक्ते सात्विकाः तावत् भगवान् गुणपरिपूर्णः आनन्दस्वरूपी इति
सात्विकाः उपासनं कुर्वन्ति। नित्यसंसारिणस्तु भगवान् गुणपूर्णः अस्ति वा न वा, आनन्दस्वरूपी वा न वा इति सन्देहेन उपासनां कुर्वन्ति। अत एव आचार्यरुच्यते स्वर्गभूनिरयचारिणः। स्वर्गलोकं गच्छन्ति, क्षीणे पुण्ये मर्त्यलोकं विशन्ति, पुनः भूलोकागमनं, तथापि सन्देहेन उपासनायाः कृतत्वात् निरयोऽपि। अतः स्वर्गभूनिरयचारिणः नित्यसंसारिणः इति मध्यम मनुष्याः, मुक्ति अयोग्याः जीवराशयः इति एतादृश विभागः आचार्यैः उक्तं तत्त्वसंख्याने इति ग्रन्थे। तत्र जीवस्य लक्षणं तु ब्रह्म, चतुर्मुख ब्रह्म मुक्तियोग्याः, सोपि उपासना इत्युक्ते यथा जीवानाम् अन्तः सः उपविश्य उपासनां करोति, कारयति च, तदनन्तरं यदा तस्य आयुः समाप्तिर्भवति तदनन्तरं तस्य मुक्तिर्, तावत्पर्यन्तम् उपासना भवत्येव। ऋजुगण प्रविष्टाः जीवाः एते। सृष्टिकर्ता तदेव, तत्र सृष्टिकर्ता ब्रह्म इत्युक्ते प्रकृतेः सकाशात् महत्तत्वं, महत्तत्वात् अहङ्कारतत्वम् इति कृत्वा सः सृजति। तदनन्तरं ये जीवाः भवन्ति तेषाम् आज्ञापि ददाति, सृष्टिं करोतु इति। एवं रीत्या सृष्टिं सः करोति, सृष्टिं करोति, अन्येषां जीवानाम् अन्तः स्थित्वा कारयति च। एवं रीत्या सृष्टिकर्तृत्वं। चक्रवर्तिनः न तत्रापि तदेव तत्र तारतम्यमस्ति, जीवानां विषये तारतम्यमस्ति, तारतम्यानुसारेण। मनुष्योत्तम एव, अत एव मुक्तियोग्य इत्युक्ते एते अम्बरीषादयः क्षितिप एवं क्षितिपशब्देन एते आगमिष्यन्ति चक्रवर्तिनः। मनुष्योत्तमः नराः इति। तत्र चातुर्वर्ण्यं मया सृष्टमिति अस्ति किल, तदनुसारेण एवं जीवस्य जीवस्य लक्षणं तु अनादिदोषयुक्तत्वेसि संसारित्वम् इति जीवस्य लक्षणम्। अज्ञानादि सति संसारित्वं जीवस्य लक्षणं। तत् समीचीनमेव। एते जीवाः असङ्ख्याकाः इति तत्र उच्यते आचार्यैः। अनागता अतीताश्च यावन्तः सहिताः क्षणाः, अतीत अनागताश्चैव यावन्तः परमाणवः, ततोप्यनन्तगुणिताः जीवानां राशयः पृथक्, परमाणुप्रदेशेऽपि ह्यनन्ता प्राणिराशयः। निमेषलवक्षणाः अतीताः अनागताः अनन्ताः, तथैव परमाणवोऽपि अनन्ताः, ततोपि अनन्ताः जीवराशयः। यत्र परमाणुरस्ति तस्मिन् प्रदेशेऽपि जीवाः सन्ति इति कृत्वा जीवाः असङ्ख्याकाः इति। अनेन वचनेन, एतादृश आचार्यवचनेन परमाणुप्रदेशेऽपि अनन्ताः जीवराशयः सन्ति इति ज्ञायते। तेऽपि जीवाः गणशोऽपि अनन्ताः, ऋजुगणाः, ऋजुपदयोग्याः जीवाः ऋजुगणाः, गरुडपदयोग्याः जीवाः तार्षगणाः, शेषपदयोग्याः जीवाः तार्षगणाः इति कृत्वा गणशोऽपि अनन्ताः। एवं तथैव कलि, कालनेमि, विप्रचित्यादि पदयोग्याः असुराः अपि
प्रत्येकम् अनन्ताः प्रत्येकम् अनन्ताः अतः तत्र आचार्यरुच्यते ब्रह्मत्वयोग्य रजो नाम देवाः पृथग्गणाः तैरेवाप्यं पदं तत्तु नैवान्यै साधनैरपि तत्र ऋजुगणप्रविष्टाः जीवाः तेषाम् अज्ञानादिदोषास्तु तथा नास्ति दोष अस्ति तदपि उक्तम् आचार्येण ऋजवो नाम ये देवाः परमोत्साहवर्जनम् ऋजुजीवानां सकाशे दोषः अज्ञानादिदोषः नास्ति परन्तु दोषः कीदृशदोषः इत्युक्ते मोक्षार्थं तेषाम् उत्साहः नास्ति इत्येव दोषः गुण अल्पत्वेन तादृशदोषः तेषां सकाशे अस्ति अतः तादृशजीवाः ऋजुपदयोग्याः जीवाः तेषां साधनानुष्ठाने यावत् सुखं तैः अवाप्यते तावत् अन्येषां नास्ति तत्र विरोधः कुत्र इत्युक्ते कलि असुरेषु तत्र विरोधः इत्युक्ते यावत् जीवाभिमानी चतुर्मुखस्य आनन्द आधिक्यं भवति तावदेव तमोयोग्य जीवाभिमानी कलि तत्र दुःख वैचित्र्यम् एवं रीत्या तेषां साधनानुष्ठानेन यथा वा ते गुणपरिपूर्णत्वेन ब्रह्मम् उपास्यन्ते तथैव एते कलि जीवाः निर्गुणः निराकारः अथवा आनन्दस्वरूपी न भवति इति कृत्वा तेषाम् उपासना भवति तमोयोग्यानां जीवानां भवति अत एव दुःख आधिक्यम् एतेषाम् इति एवं रीत्या दुःखादिकास्तेषु तेप्येवं ब्रह्मवद्गणाः तथा तथान्येप्यसुराः सर्वे गणा योग्यतया सदा इति एतादृश वचनेन तमोयोग्यजीवाः कथं भवन्ति जीवाभिमानी सात्विक अभिमानी जीवाः कथं भवन्ति इति विचारं प्रदर्श्य तत्र इदानीं प्रमेयभागं जीवः नित्यः इति उच्यते तत्र नित्यो नित्यानां चेतनश्चेतनानाम् एको बहूनां यो विदधाति कामान् तमात्मस्थं यो नुपश्यन्ति धीराः तेषां शान्तिः शाश्वती नेतरेषाम् इति कठोपनिषदि उक्तमस्ति जीवस्य नित्यत्वं नित्यो नित्यानां नित्यत्वेन प्रतीयमानानां वस्तूनां जीवानां सकाशात् परमनित्यः भगवान् ब्रह्मा चेतनत्वेन प्रतीयमानानां वस्तूनां जीवानां सकाशात् परमचेतनः भगवान् इति प्रतीयते चेतनत्वं प्रतीयते जीवस्य नित्यत्वमपि अनेन वाक्येन प्रतीयते तथैव गीतायामपि न त्वेवाहं जातुनासं न त्वं नेमेन जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् इत्यादि वाक्येन बहुधा नित्यत्वम् उक्तमस्ति यथा अहं नित्यः सर्ववेदान्तेषु प्रसिद्धः एवं त्वम् एते जनाधिपाश्च नित्याः इति बहुधा वर्णितमस्ति तत्रापि देहव्यतिरिक्त आत्मा इत्यपि साधितमस्ति देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा इत्यादि वाक्येन प्रतिपादितमस्ति अतः एतादृश परिशीलनेन ज्ञायते जीवः नित्यः इति तत्र एवं प्रश्नः जीवस्य नित्यत्वे नित्यस्य वस्तुनः त्रिकालेष्वपि विद्यमानत्वात् उत्पत्तिर्नास्ति तथा च जीवोऽपि नित्यश्चेत् तस्य उत्पत्तिर्नास्ति तथा च अनुमानं जीवः नोत्पत्तिमान् अनादित्वात् ईश्वरवत् ईश्वरः अनादित्वादेव तस्य उत्पत्तिर्यथा नास्ति तथैव जीवस्यापि अनादित्वादेव नित्य उत्पत्तिमत्वं नास्ति उत्पत्तिमान् न भवति जीवः इति जीवस्य उत्पत्ति अभावः प्रतीयते तथा सति जीवस्य
उत्पत्तिर्नास्ति इति उच्यते चेत् तर्हि प्रलये धर्माधर्माश्रयत्वेन कर्ता जीवस्य अभावात् धर्माधर्माख्यम् अदृष्टमपि न स्यात्। अदृष्टस्य च अभावे सर्वोत्पत्तिनिमित्त कारण अभावात् सकल कार्यस्य उत्पत्तेः अभाव प्रसंगः। परन्तु आचार्यैः उक्तम् अतः जीवस्य नित्यत्वेपि उत्पत्तिरस्ति इत्येव वक्तव्यम्। आचार्यैः उच्यते धर्माधर्माश्रयत्वेन स्वीकार्योऽपि नरोलये इति। धर्माधर्माश्रयत्वेन जीवः प्रलयकाले अस्ति इति वक्तव्यम्। तथा च स एव प्रलयेऽपि धर्माधर्माश्रयः भवति इति साधितमस्ति। एतत् सर्वमपि ज्ञाधिकरणे उक्तमस्ति। ज्ञो अत एव इति सूत्रम्। ज्ञः जानाति इति ज्ञः जीवः अत एव परमेश्वरसकाशादेव उत्पद्यते इति तत्र प्रतिपादितं। यद्यपि जीवः नित्यः, नित्योऽपि तस्य उत्पत्तिरस्ति। तत् कथम् इति पश्यामः। आचार्यैः उच्यते तत्रैव व्याख्यानावसरे अनादि अनादि नित्यः एवम् एवम् अनादि एवम् एवम् अनादि नित्योपि तस्य उत्पत्तिरस्ति इति इदम् उच्यते। तदेव उच्यते उत्पत्ति कथमिति उत्पत्ति कथमिति प्रथमतः भवतां प्रवचनं समाप्यतां तदनन्तरं तावत् प्रश्नः न इदानीं कथम् उत्पत्तिरिति उच्यते तदेव। नित्यस्यापि जीवस्य उत्पत्तिरस्ति इति कथम् इत्युक्ते आचार्यरुच्यते नित्यस्यापि जीवस्य उपाध्यपेक्षया उत्पत्तिरस्ति। उत्पद्यन्ते चिदात्मानो नित्यानित्या चिदात्मनः उपाध्यपेक्षया तेषाम् उत्पत्तिरपि गीयते। तत्र उपाध्यपेक्षया जीवस्य उत्पत्तिः। उपाधिस्तु किम् इत्युक्ते जीव उपादेः शरीरस्य उत्पत्तिमत्वात् तादृशदेहयोगरूप उत्पत्तिरेव तस्य उत्पत्तिः। तत्र जीवस्य देहचतुष्टयमस्ति। स्वरूपदेहः, लिङ्गदेहः, अनिरुद्धदेहः, स्थूलदेहः। स्वरूपदेहस्य नाशो नास्ति, तत्तावत् नित्यमेव। जीवस्वरूपमेव देहमपि स्वरूपदेहस्य नित्यत्वात् तस्य उत्पत्तिर्नास्ति। तदुपरि लिङ्गदेहमस्ति। तथा आरब्धं तस्य संसारित्वं। यावत्पर्यन्तं लिङ्गदेहः तस्य अस्ति सः संसारी एव भवति। अतः स्वरूपदेहोपरि लिङ्गदेहः, तदनन्तरं तदुपरि अनिरुद्धदेहः। सृष्टिकाले अनिरुद्धनामकपरमात्मेन सः सृष्टो भवति, तथा अनिरुद्धदेहः। तदनन्तरं तदुपरि तस्य कर्मवशात्, शुभाशुभकर्मवशात् स्थूलदेहप्राप्तिः। तदेव इदानीं तादृशदेहस्तु अनित्यः, तस्य नाशोऽस्ति। अतएव आचार्येण उक्तम् उपाध्यपेक्षया तेषाम् उत्पत्तिरपि गीयते। स्वरूपदेहापेक्षया नित्यत्वम्, एतादृश स्थूलदेहापेक्षया तस्य उत्पत्तिः। तत्र उत्पत्तिरपि मुख्य उत्पत्तिर्न, देहयोगवियोग। जन्म मृति तावत् लिंग तत्र सः तावत् लिङ्गदेहस्य कारणम् एतावदेव। यावत्पर्यन्तं लिङ्गदेहमस्ति तावत्पर्यन्तं तस्य मोक्षः न भवति। लिङ्गदेहभङ्गानन्तरं स्वरूपदेह प्राप्तिर्भवति, तदा एव तस्य मोक्षः। न न न तदेव सः तावत् मोक्षप्राप्त्यर्थं साधन अनुष्ठानं कर्तव्यं। न इत्युक्ते तथा न। मुक्तावस्था कदा भवति? लिङ्गदेह यदा विरजानद्यां सः स्नातो भवति तदा लिङ्गदेहभङ्गः भवति।
लिंगदेह भंग अनन्तरं तस्य स्वरूपदेह प्राप्तिर्भवति तदा एव आनंद आविर्भावः स एव मोक्षः। तथा तथा तत् तद् यथा वा इदानीं तण्डुलधान्यमस्ति, तण्डुलधान्योपरि तण्डुल उत्पत्तिसमये एव तदुपरि शुष्कोत्पत्तिः यथा भवति तदेव लिङ्गदेहः तदेव। अनिरुद्धदेहोत्पत्तिः तदनन्तरं स्थूलदेहोत्पत्तिः। एवम् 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 कारणं लिङ्गदेहोत्पत्तौ कारणं तावत् एतावदेव इत्युक्ते तत्र एतादृश मानुषशरीरेण साधनं कृत्वा तत्र तदेव इत्युक्ते साधन एवम् एतावद्रीत्या तत्र स्वदेहयोगयुगमो नाम जन्ममृति पुरा ईष्यते ह्येव जीवस्य मुक्तिर्न तु हरेः क्वचित् इति तत्र पराधीनविशेष अवाप्तिरेव उत्पत्ति। पराधीनविशेषो नाम शरीररूपविशेषः, तादृशविशेष अवाप्तिरेव उत्पत्ति इति कृत्वा जीवः नित्योपि उत्पत्तिमान् भवति इति। तदनन्तरं सन्देहः दर्पणे अस्माकं प्रतिबिम्बः दृश्यते। यथा दर्पणनाशात् प्रतिबिम्बनाशः भवति तथा देहरूप उपाधिनाशात् देहान्तर्गतजीवस्यापि नाशः भवति इति चेत् तत्र एवं समाधानम् आचार्यैरुच्यते। दर्पणोपाधिसत्त्वे नियमेन जडवस्तूनां प्रतिबिम्बः भवितव्यमिति नियमः नास्ति। तत्र उपाधिः अन्यत् प्रतिबिम्बः अन्यः। परन्तु जीवविषये उपाधिप्रतिबिम्बयोः नित्यत्वात् तयोर्भेद एव नास्ति। उपाधिस्तु स्वरूपदेहः प्रतिबिम्बस्तु जीवः। उभयमपि नित्यत्वात् उपादेः स्वरूपदेहस्य नाशः नास्ति इति कृत्वा जीवः नित्य एव, तस्य नाशो नास्ति। परन्तु अनित्यत्वेन परिगणितं जीवस्य अन्यत् पाञ्चभौतिकदेहमस्ति, तस्यैव नाशः। अतः जीवनित्यत्वे किमपि बाधकं नास्ति। तादृश पाञ्चभौतिकदेहस्यैव नाशः। पाञ्चभौतिकदेह नाशे सति जीवोपि नष्टो भवति इति नास्ति। शुभाशुभकृतं कर्म गच्छन्तम् अनुगच्छति। देहं पाञ्चभौतिकदेहं परित्यज्य ततोपि तः उपरि गच्छति इति वचनमस्ति। तत्र देहनाशो नाम पाञ्चभौतिकदेहनाशः, तन्नष्टो अपि तस्य नाशः न भवति। उपाधिस्तु स्वरूपदेहः तत्तावत् नित्यमिति कृत्वा उपाधि प्रतिबिम्बयोः नित्यत्वात् जीवस्य नाशः न भवति। अपि च तत्रापि सन्देहः, इदानीं दर्पणसान्निध्यं नास्ति। सान्निध्य अभावात् प्रतिबिम्बः दर्पणे न भवति, प्रतिबिम्बः दर्पणे न भवति। तथा बिम्बरूपी परमात्मनः सकाशात् जीवस्य वा अथवा उपाधि देहस्य वा सान्निध्य अभावात् प्रतिबिम्बः जीवोपि न स्यात् इति चेत्, इत्युक्ते नैमित्तिकनाशः जीवस्य आयातम् इति आक्षेपः। तत्रापि एवं समाधानं, जीवस्तु कस्य प्रतिबिम्बः? विश्वव्यापी परमात्मनः प्रतिबिम्बः। परमात्मा तावत् सर्वत्रापि तत्सृष्टा तदेवानुप्राविशत्। जगत्सृष्टिं कृत्वा जगतन्तः पाति, अन्तः प्रविष्टः, तेन विना तृणमपि न चलते इत्यादि वाक्यानुसारेण विश्वव्यापी भगवान्, तस्य प्रतिबिम्बः जीवः। अतः
जीवस्य परमात्मनः सान्निध्यं सर्वदा सर्वत्र अस्ति, अतः तथा च सान्निध्यनाशः नास्ति। बिम्बप्रतिबिम्बयोः बिम्बो उपाद्योः सत्त्वे च जीवस्य नाशः न भवति, अतः जीवः नित्यः, तस्य तु पराधीनशरीरलक्षणविशेषाप्तिरेव उत्पत्तिः इति कृत्वा नित्यत्वं साधितम्। तदनन्तरं जीवः अणुः, अणु इति द्वैतमते अस्ति। जीवः अणुरेव न व्याप्तः इति। तत्र केचन वदन्ति जीवः व्याप्तः इति। तत्र व्याप्तत्वे युक्तिरस्ति, तथा एवमेव वक्तुं न शक्यते, युक्तिरस्ति, तच्च इत्थं। जीवस्य अणुत्वे, जीवः अणु इति यदि उच्यते तर्हि कमनीयकान्तालिङ्गनेन सर्वाङ्गीणसुखानुभवस्य सार्वजनीनत्वात् सर्वदेहगतस्पर्शज्ञानं न स्यात्। यदि जीवः अणु भवति सकलदेहगतस्पर्शज्ञानं ततो अनुभवसिद्धं सर्वेषामपि, कान्तालिङ्गनेन तनयालिङ्गनेन सुखानुभवः सर्व अनुभवसिद्धः। यदि अणुर्भवति तर्हि सर्वदेहगतस्पर्शज्ञानं तस्य न स्यात् इति एकम्। अपि च शुष्क्लीं भक्षयतः रूपरसगन्धस्पर्शशब्दानां युगपदेव चक्षुरादिभिः इन्द्रियैः ज्ञानस्य अनुभवसिद्धत्वात्। शुष्क्ली भक्षण समये शष्कुली सारी शष्कुली भक्षण समये युगपदेव रूपरसगन्धस्पर्श शब्दानां युगपदेव चक्षुरादिभिः इन्द्रियैः ज्ञानस्य अनुभव सिद्धत्वात् चक्षुरादिकरणैः आत्मनः युगपत् प्राप्तिश्च अणुत्वे न युज्यते। इंद्रियं तावत् प्राप्य अर्थक्रियाकारी। यदि जीवः अणु भवति इंद्रियेण साकं तावत्पर्यन्तं तस्य प्रवृत्तिर्वा प्राप्तिर्वा न भवति इति कृत्वा युगपत्काले तादृशज्ञानं कथम् इति युक्तिद्वयम्। एतादृशयुक्त्या जीवः व्याप्तः इत्येव पूर्वपक्षः। तत्र एवम् उच्यते, तत्रोक्तं सूत्रकारेण उत्क्रान्तिगत्या गतीनाम् इति सूत्रम्। तत्र आचार्यैः उच्यते जीवः अणुरेव न व्याप्तः, उत्क्रान्तिगत्या गतिमत्वात्। तस्य तत्र च प्रमाणं सोऽस्मात् शरीरात् उत्क्रम्य अमुं लोकम् अभिगच्छति, अमुष्माद् इमं लोकम् आगच्छति, स गर्भी भवति, स प्रसूयते, स कर्म कुरुते। साधना अनुष्ठान अनन्तरं सः एतत् शरीरात् उत्क्रम्य अमुं लोकं परलोकम् अभिगच्छति, परलोकात् पुनः इमं लोकं भूलोकं प्रति आगच्छति, सः गर्भं प्रविशति, सः उत्पत्तिमान् भवति, सः कर्म कुरुते इति एतादृश श्रुति वाक्यानुसारेण ज्ञायते। जीवः अणुः, तस्य उत्क्रांति गति इत्यादिरस्ति। यदि जीवः तत्र समीचीनम् अणुत्वं समर्थ्य यदि जीवः तत्रापि अनुमानं जीवः अणुरेव उत्क्रांतिगत्या गतिमत्वात् इति। अत्रापि अप्रयोजनशङ्का, हेतुरस्तु साध्यं मास्तु, उत्क्रांतिगत्या गतिमत्वम् अस्तु, अणुत्वं मास्तु इत्युक्ते व्याप्तत्वं, कारणाभावेपि कार्यमस्तु इति उक्तं भवति। यदि जीवः व्याप्तः स्यात् तर्हि उत्क्रान्त्यादिमान् न स्यात्। तत्रापि विपक्षे बाधकतर्कमस्ति। यदि जीवः व्याप्तः स्यात्
तर्हि उत्क्रान्त्यादिमान् न स्यात् तत्र च दृष्टान्तं व्याप्तद्रव्यं व्योमादिकं व्याप्तद्रव्यस्य व्योमादेः उत्क्रान्त्यादिः नास्ति अतः तथैव व्याप्तः जीवः अपि यदि स्यात् तर्हि उत्क्रान्त्यादिमान् न स्यात् इति विपक्षे बाधकस्य विद्यमानत्वादेव अनुमानं सुष्ठु तत्र अप्रयोगशङ्का कर्तुं न शक्यते। अपि च तत्र किञ्चित् केचन वदन्ति जीवस्य व्याप्तत्वम् अङ्गीकुर्मः कियत् इत्युक्ते शरीरपरिमाणत्वेन यत् शरीरं प्राप्यते तत् शरीरावच्छेदेन तस्य व्याप्तिः इति शरीरपरिमितत्व अङ्गीकारेण एतादृशरूपेण जीवः व्याप्तः इति केचन वदन्ति। तत्रापि उक्तमस्ति सूत्रकारेण एवञ्च आत्मा अकारस्त्यम् इति अनेन सूत्रेण बहु उक्तमस्ति किञ्चिदेव वदामः। तत्र एवम् अभिप्रायः आचार्यस्य यदि शरीरपरिमाणत्वेन जीवस्य व्याप्तत्वम् उच्यते तर्हि मशकादिशरीरं प्राप्तवतः जीवस्य मशकादिशरीरं प्राप्तम् इदानीं तस्य जीवस्य स्वकर्मवशात् गजादिस्थूलशरीरप्राप्तौ स्थूलप्राप्तौ तत्र गजशरीरे एकदेशे स्थितिः अन्यत्र स्थित्यभावः इति गजशरीरावच्छेदेन व्याप्तिर्न स्यादिति अपूर्णता। अपि च यदि च गजशरीरावच्छेदेन तस्य जीवस्य व्याप्तिः उच्यते तर्हि स्वकर्मवशात् पुनः मशकशरीरप्राप्तौ तत्र मशकशरीरे अधिकस्थानम् अलब्धवतः जीवस्य तच्छरीरात् बहिरपि अवस्थानं स्यात् इति अतिरेकः स्यात्। अतः शरीरपरिमाणत्वेन न व्याप्तत्वं जीवस्य वक्तुं न शक्यते। अतः जीवस्य अणुत्वेपि तस्य शरीरे एकदेशे स्थितिः न तु सर्वशरीरे इति तत्रापि केचन वदन्ति जीवः अणु इति अङ्गीकुर्मः तस्य शरीरे एकदेशे स्थितिः न तु सर्वशरीरे तर्हि तत्र परिज्ञानं तस्य न भवति। इत्युक्ते पादे हृदि प्रदेशे जीवः अस्ति चेत् पादवेदना ज्ञानं तस्य न भवेत् इति। कुतः एकदेशे स्थितिः नान्यत्र अतः तादृशपरिज्ञानम् अणुत्वेपि अस्ति किल इति शङ्का। अतः जीवः व्याप्तः इत्येव तत्र उच्यते आचार्यैः सूत्रकारेण यदुक्तं तदेव आचार्यैः उच्यते नान्यत्। एतेषाम् आचार्याणां बोधकाः सूत्रकाराः एव इति कृत्वा तत्र उच्यते अविरोधश्चन्दनवत् इति। जीवः अणुः जीवस्य अणुत्वेपि सर्वशरीरव्याप्तिः इत्युक्ते मशकशरीरो वा भवेत् गजशरीरो वा भवेत् अथवा प्राणिशरीरो वा भवेत् सर्वशरीरव्याप्तिः युज्यते अणुत्वेपि। तत्र च दृष्टान्तं शरीर एकदेशपतितचन्दनबिन्दोः इदानीन्तनकाले सर्वेषाम् अनुभवः अयमस्ति स्प्रे कुर्वन्ति किल स्प्रे तावत् शरीरे भवति परन्तु तस्य वासना तस्य परिमलं तावत् कोष्ठपूर्णं भवति। तत् कथं तदेव सूत्रकारेण उच्यते शरीर एकदेशपतितचन्दनबिन्दोः स्वांशैः सर्वशरीरव्याप्तिरस्ति तथा अणोरपि जीवस्य स्वांशैः सर्वशरीरव्याप्तिरस्ति अतः तत्र परिज्ञानविरोधः नास्ति। अन्यदपि उक्तम् आचार्यैः गुणाद्वा आलोकवत् इति सूत्रव्याख्यानसवरे अणोरपि जीवस्य शरीरव्याप्तिः चिद्गुणस्य व्याप्तत्वेन उच्यते उपपद्यते। यथा आलोकस्य दीपः एकत्रैव अस्ति परन्तु तत्र प्रकाशः सर्वत्र भवति तत् कथम् इत्युक्ते आलोकस्य दीपस्य प्रकाशगुणेन व्याप्तिः ज्योतिरूपेण अव्याप्तिः यथा उच्यते तथैव चिद्गुणेन व्याप्तिः
जीवरूपेण अव्याप्तिः इति कृत्वा इति बहुधा प्रकारेण जीवस्य अणुत्वं साधितम् अपि च एतावत् पर्यन्तम् अपि च साधनीयं वक्तव्यो विषयः किञ्चिदस्ति जीवः भिन्नः एवम् आनन्दस्वरूपः इति तत्र किञ्चिदेव निमेषद्वयपर्यन्तमेव उक्त्वा विरमामि निमेषद्वयपर्यन्तमेव जीवः आनन्दस्वरूपः इति आनन्दस्वरूपश्चेत् संसारे आनन्दः किमर्थं नाभिव्यज्यते इत्युक्ते आचार्यरुच्यते स्वगुणाच्छादिकात्वेका परमाच्छादिका परा स्वगुणाच्छादिकां हत्वा परमाच्छादिकां परां व्यागुट्य मोक्षपदवीं ददाति पुरुषोत्तमः आचार्यरुक्तं मुक्तिः नैज सुखानुभूतिः मुक्तिस्तु आनंद सुख आनंद आविर्भाव एव मोक्षः इति आनंद आविर्भावस्य विघ्नतया अस्ति तत्र द्वयम् आवरणद्वयम् अविद्या ईश्वर इच्छा अविद्या तावत् संसार अवस्थायाम् आवरणत्वेन आवृय तत्र आवरण अविद्या एव जीवम् आच्छादयति अतः आनंद आविर्भावः न भवति अतः यदा शास्त्रजन्यज्ञानं भवति अपरोक्षज्ञानं भवति तदा स्वगुणाच्छादिकां हत्वा अविद्यां संपूर्णं नाशयित्वा तदनन्तरम् आनंद आविर्भावः भवति संपूर्ण आनंद आविर्भावः न भवति किञ्चित् भवति संपूर्ण आनंद आविर्भावः कदा भवति इत्युक्ते अन्यत् आवरणमस्ति ईश्वर इच्छा आवरणम् ईश्वर इच्छा आवरणं यदा अपसार्यते तदा बिंबरूपी परमात्मा दर्शनं भवति बिंबदर्शनेनैव परममोक्षः सकलविध आनंद आविर्भावः भवति इति सः जीवः आनन्दस्वरूपः इत्युक्त्वा मम कालावकाश दत्तवद्भ्यः संस्थायाः निदेशकेभ्यः उपनिदेशकेभ्यः सर्वेभ्यः धन्यवादम् उक्त्वा विरमामि श्रीकृष्णार्पणमस्तु We are thankful to Professor Upadhyaya. Now Dr. P. Ramanujam is on his way. He is caught in the rain. So we would request Professor Swaminatha Shastri. He has already been introduced. So Professor Swaminatha Shastri will talk on